ಶ್ರೀ ಅಯ್ಯಪ್ಪ ಸ್ವಾಮಿವಾರಿ ಶರಣುಘೋಷ. ಸ್ವಾಮಿಯೇ, ಹರಿಹರ ಸುತನೇ, ಆಪದ ಬಾಂಧವನೇ, ಅನಾಥ ರಕ್ಷಕಜಂ, ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕನೇ, ಅನ್ನದಾನ ಪ್ರಭುವೇ, ಅಯ್ಯಪ್ಪನೇ, ಅರಿಯಂಗಪು ಅಯ್ಯವೇ, ಅಚ್ಚನ್ ಕೊಯ್ಯಲ್ ಅರಸೇ, ಕುಲುತ್ತಪುಲೈ ಬಾಲಕನೈ, ಎರುಮ್ಮಲೈ ಶಾಸ್ತವೇ, ವಾವರ್ ಸ್ವಾಮಿಯೇ, ಕನ್ನಿಮುಲ ಮಹಾಗಣಪತಿಯೇ, ನಾಗರಾಜವೇ, ಮಲ್ಲಿಕಾಪುರತ್ತು ಲೋಕದೇವಿ ಮಾತವೇ, ಕರ್ಪೂರಪ್ಪ ಸ್ವಾಮಿಯೇ, ಸೇವವಿಪ್ಪರ್ ಕಾನಂದಮೂರ್ತಿಯೇ, ಕಾಶಿವಾಸೇ, ಹರಿದ್ವಾರ ನಿವಾಸಿನೇ, ಹರಿದ್ವಾರ ನಿವಾಸಿಯೇ, ಶ್ರೀರಂಗಪಟ್ಟಣ ವಾಸಿಯೇ, ಕರ್ಪುರತ್ತು ವಾಸಿಯೇ, ಗೊಲ್ಲುಪ್ಪುಡಿ ಧರ್ಮಶಾಸ್ತ್ರವೇ, ಸದ್ಗುರುನಾಥನೇ, ವಿಲ್ಲಲಿ ವೀರನೇ, ವೀರಮಣಿಕಂಠನೇ, ಧರ್ಮಶಾಸ್ತ್ರವೇ, ಶರಣಿಘೋಷ ಪ್ರಿಯನೇ, ಕಾಂತಮಲೈ ವಾಸನೆ, ಪೊನ್ನಾಂಬಲವಸನೆ, ಪಂಬಾ ಶಿಶುವೇ, ಪಂದಲ ರಾಜಕುಮಾರುಣೆ, ವಾವರನ್ ತೊಲನೆ, ಮಹಿನಿಸುತನೆ, ಕಣ್ಕಂಡ ದೈವಮೇ, ಕಲಿಯುಗ ವರದಮೇ, ಸರ್ವರೋಗ ನಿವಾರಣಿ ಧನ್ವಂತರ ಮೂರ್ತಿಯೇ, ಮಹಿಷಿ ಮರ್ದನನೇ, ಪೂರ್ಣ ಪುಷ್ಕಲ ನಾದನೆ, ವನ್ಪುಲಿ ವಾಹನನೇ, ಭಕ್ತವತ್ಸಲನೇ, ಭೂಲೋಕನಾಥನೇ, ಅಯ್ಯಂದುಮುಲೈ ವಾಸರೇ, ಶಬರಿ ಗಿರೀಶನೇ, ಯರುಮುಡಿ ಪ್ರಿಯುನೇ, ಅಭಿಷೇಕ ಪ್ರಿಯುನೇ, ವೇದಪೊರಲೈ ನಿತ್ಯ ಬ್ರಹ್ಮಚಾರಿಯೇ, ಸರ್ವಮಂಗಲದಾಯಿನೇ, ವೀರದಿ ವೀರನೇ, ಓಂಕಾರ ಪೊರುಳೈ, ಆನಂದರೂಪನೇ, ಭಕ್ತಚಿತ್ತದಿ ವಾಸನೆ, ಆಶ್ರಿತವತ್ಸಲನೇ, ಭೂತಗಣಾಧಿಪತಯೇ, ಶಕ್ತಿರೂಪಯೇ, ಶಾಂತಮೂರ್ತಯೇ, ಪದುನೆಟ್ಟಾಂಬಡಿಕಿ ಆಧಿಪತಿಯೇ, ಉತ್ತಮ ಪುರುಷನೇ, ಭೂಷಿಕುಲೈ ರಕ್ಷಕನೇ, ವೇದಪ್ರಿಯನೇ, ಉತ್ತರ ನಕ್ಷತ್ರ ಜಾತಕನೇ, ತಪೋಧನನೇ, ಮಂಗಲ್ ಕುಲದೈವಮೇ, ಜಗನ್ಮೋಹನೇ, ಮೋಹನ್ ರೂಪನೇ, ಮಾಧವ ಸುತನೇ, ಯದುಕುಲ ವೀರನೇ, ಮಾಮಲೈವಾಸನೇ, ಷಣ್ಮುಖ ಸೋದರನೇ, ವೇದಾಂತ ರೂಪನೇ, ಶಂಕರ್ ಸುತನೇ, ಶತ್ರು ಸಂಹಾರನೇ, ಸದ್ಗುಣಮೂರ್ತಿಯೇ, ಪರಾಶಕ್ತಿಯೇ, ಪರಾತ್ವರಣ ಪರಂ ಜ್ಯೋತಿಯೇ, ಹೇಮಪ್ರಿಯನೇ, ಗಣಪತಿ ಸೋದರನೇ, ಕಟ್ಟಲ ವಿಷರಾಮಯೇ, ವಿಷ್ಣುಸುತನೇ, ಸಕಲ सकलकलावल्लभने। लोकरक्षकने। अमितगुणकरणे। अलङ्कारप्रियने। कन्निमूर्ते कर्पूरणे। भुवनेश्वरने। मातापितगुरुदैवमे। स्वामियेन् पुङ्गवनमे। आलुदनादिये। आलुदामेडे। कल्लडं कुण्ड्रे। करिमलै एट्रमे। करिमलै एरेक्कमे। पेरियन् पेट्टमे। स्वामियन् पुङ्गवनमे। आलुदनदिये। आलुदामिडे। कल्लडं कुण्ड्रे। करिमलै एट्रमे। करिमलै एरेक्कमे। पेरियन् वट्टमे। चेरियन् वट्टमे। पम्बानदिये। पम्बयल् विलक्के। नीलिमलै एट्रमे। अप्पचिमेडे। शबरिपीठमे। शरङ्गत्तु आलये। जन्मकुलमे। पदुनेट्टाम्बडिये। नेय्याभिषेकप्रियुने। कर्पूरज्योतिये। ज्योतिस्वरूपुने। मकरज्योतिये। ओं श्री हरिहरसुतने आनन्दचित्तन् अय्यन् अय्यप्पन् स्वामिये। शास्त्रस्तुति आदिशङ्कर प्रणितमु। लोकवीरं महापूज्यं सर्वरक्षकरं विभुं। पार्वतीहृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्वाम्दं विष्णुशम्भु प्रियं सुतं। क्षिप्रप्रसाद निरन्तं शास्तारं प्रणमाम्यहम्। मातमाताङ्गगमनं कारुण्यमूर्ति परितं। सर्वविघ्नोहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मत्शत्रुविनाशनम्। अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्ड्यस्य शवंशतिलकं केरणिकल् विग्रहम्। अर्थत्राणिपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्य मेतोद्य नित्यं शुद्धं पठेन्नरः। तस्य प्रसन्नो भगवान् शास्ता वसति मानसे। यस्य धन्वन्तरि माता पिता रुद्रो भिषक् नमः। त्वं शास्तारमहं वन्दे महावैद्यं दयानिधिम्। अरुणोदयसङ्कशं नीलकुण्डं धारणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनं। चापबाणं महावस्ते रौण्यवेतराज्ञा दक्षिणे। विलसत् कुण्डधरं वन्देऽहं विष्णुनन्दनं। व्यापृरूढं रक्तनेत्रं स्वर्णमूलविभूषणं वीरपट्टधरं घोरं वन्देऽहं शम्भुनन्दनं। किङ्किणो यड्डनि भूषेशं पूर्णचन्द्रनिभावनं किरतरूपशास्तारं वन्देऽहं पाण्ड्यनन्दनं। भूतभेतालसंसेहं काञ्चनाद्रविनिवासितं मणिकण्ठमिति ख्यातं वन्देऽहं शक्तिनन्दनं। शबरीपार्वते पूज्यं शान्तिमानसा संस्थितं भक्तम पापहन्तरम् अय्यप्पं प्रणमाम्यहम्। स्वामिये शरणमय्यप्प। श्लोकम् ॐ श्री भूतनाथ सदानन्द सर्वभूतदयापरा रक्ष रक्ष महाबाहो शास्ते तुभ्यं नमो नमः। प्रदक्षिणं श्लोकं यानि कानि च पापानि जन्मान्तरकृतनाच्य तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्माहं पापात्मपापसम्भवः त्रहिमं कृपया देव शरणागतवत्सला अन्यद शरणं नास्ता त्वमेव शरणं मम। तस्मात् कारुण्यभावेनं रक्ष रक्ष जनार्दन रक्ष रक्षो धर्मशास्त्र। श्री अय्यप्प स्वामी नमः। अनंतकोटि प्रदक्षिण नमस्करण समर्पयामि।